सवितृथ्वस्तार्यो मार्यार्यमैन्द्रमित्र तथभूषणस्ते विद्वांसादित्ये प्रकाशिते लोका लोकाचलयुनमलयुते महेन्द्रमलयुसैः शक्तिवद्धृत्य विन्ध्यपारुजात् सप्तगुणाजला मदङ्गहिरण्यशृङ्गमायवस्किष्किन्धनश्चमूकाक्षैः पञ्चभैरवहाजये समधिष्ठिते लवणे सुसुरा सर्पिदधि क्षीरोदकार्वैर्लक्षजोरमर्मविस्तीर्ण लवणसमुद्रे शुद्धोदकारन्वैर्वलयागारी रामते दक्षिणे पूर्वभोगो बदरिकारण्ये दण्डकारण्ये विन्ध्यकारण्ये द्राक्षारण्ये वृक्षारण्ये कामिकारण्ये नैमिषारण्ये चम्बकारण्ये गृहदेवदारकारण्यादि दशारण्यादिते अङ्गभङ्गकलिङ्गकालिङ्गकाश्मीरकाम्भोजकामरूपसौवीरसौराष्ट्र महाराष्ट्रमगधमालवपाञ्चाल नेपलकेरलचोरलपाञ्चालकौलमलयाल सिंहलद्रविलद्राविलकर्णाटनाटपानाटपानाटपान्निषपुरीन्ध्रान्ध्रहुरुन्नदसारण भोजकदिकदुर्गान्धार विदर्भवेहपाहुलीकबर्बरकेकजकोसलकुन्दलगिराट शूरसेन टङ्कणकुङ्कण मध्यमधुरासैन्धवा पार्शिखादूर्जर यामनजमुराज्वालान्ध्रविशेष देशभाषा भूमिपाला विचित्रा चित्रिते जम्बूप्लक्षिता पुष्करा सप्तद्वीपगद्वीपिते इन्द्रद्वीपकशैरुताम्रगभक्तिपुन्नागसौम्यगान्धर्वचारण भारतेति नवखण्डाखण्डिते भूमिपरिधिमध्ये भागीरथी गौतमी नर्मदाजमुनिया जमुना सरस्वती कृष्णवेणी बाहुधा भीमरती तुङ्गभद्रादेनिकामलाभरी कावेरी कृतमाला ताम्रवर्णी शोका कौशिके गण्डकी वशिष्ठा कमला फल्गुणी चित्रिका गास्कवी सरजो शोका विदर्भावेहा गोमवती गोमन्वती वा शीघ्रगामिनी शीघ्रत्री नृपद्वती बाहुधा शिखरतो या चिन्नभागा प्रणीता प्रभा शारदा वारुणी रेणुका भञ्जरा वक्रगामी तापावयोस्तुषिणा नैमिषा महालयात्रमुहूर्ता गङ्गा सागरा प्रणीत इन्द्रावती ब्रह्मनिर्मित कुशावती कुशोद्वर्तिनी नृपद्वर्तिनी पम्पा कावेरी सिन्धुस्वर्णमुखी देवासुरानी कालिङ्गी सूत्रावः सूर्यसुताचिरे कपुणी नदी पवित्रिते हरिश्चन्द्रनलगुरुगुच्छपुरूनवसकरगातवीर्यस्य पुण्यचक्रवर्तयश्च ऋत्रिते हरिश्चन्द्रनगुधलीपजातिरङ्गसेन शिशुपालदन्तवक्रकारणे विश्वान्धकातुरा सिन्धुद्वीपगतशरथरामलक्ष्मणभरतशत्रुघ्ना अतिथितुम्भुरु अग्निवर्णचन्द्रभीष्मधृतराष्ट्रपाण्डुराज विभ्रधर्मराज भीमसेनाद्रवृधा देवशुम्भरा भारतत्तबाना क्रूरशुद्धस्पक्षेण जन्मे जयराजनरेन्द्र द्रुपदमध्यवल्लभसैन्धवघटोध्वजमब्रुवाहर इन्द्रजुम्नजुश्चुम् निधातुगरुमाम्बरीषा महालावण्यकुलावतं सचरित्रिते उमाजिन्दिरा वाणी सुचीतारुक्मे मण्डोदये कुण्ड्याल्यासुच्च भावा गान्धार्याम्बाम्बालिका सौख्याजित्करम् सती सुमित्रा कैके गिरोही गुप्जा सती सुरभि कामधेनु सा कुन्त्री हैमती पुष्पनन्दी जातिस्तुवर्णजा पुण्यपतिव्रतयश्चरित्रिते अयोध्याम् सामाय काशी काञ्चीत्यवन्तिकामरी द्वारवती श्रीरङ्गम् भवरम् मुक्तेशम् नैमित्तिकम् देवादिकम् ताङ्काकुलम् कोणार्कम् हरिपुरीम् वेङ्कटाजलम् वेदाजलम् हस्याजलम् भद्राजलम् वर्णरङ्गीम् मार्कण्डेयपुरीम् श्रीकूर्मम् महोबलम् नन्दिग्रामम् केदारम् कमलाजलमरुणाजलमभ्रसदीम् नारायणाजलम् वेदाजलम् मेलुगुण्डपर्णशालाम् गजाजपुण्यक्षेत्रे सकलवत्सामुष्करहतम् भूरेखाया पूरदिग्भागे अहरे द्वितीये यामे तृतीये मुहूर्ते चक्षुमन्वन्तरे व्यतीतेषु सप्तमे वैमस्मद्मन्वन्तरे कृतत्रे तद्वापादकलियुगे त्यादे त्रयः सूर्यमण्डलपर्यन्तम् राशेर्वर्षसहस्रावधाने एकैकतिलापकर्षक्रमेण सर्वराश्यपकर्षितसंहितकाले ब्रह्मलोके नित्यनिवाससिद्ध्यर्थम् माशयध्रुवमण्डलपर्यन्तम् कृतराशेर्वर्षसहस्रावधाने एकैकमा
आकाशापकर्ष क्रमेण सर्वराश्यपकर्षित संहित काले यवैश्चंद्रमंडल पर्यंतम कृतराशेर्वर्ष सहस्रावधाने ध्रुवमंडल पर्यंतम कृतराशेर्वर्षास्त्रावधाने एकैकवासाभिक्रमेण सर्वराश्र पकर्षमित काले ब्रह्मलोके नित्यनिवासदेध्यर्थम् अंदरों नंदी त्रिगुणी कृता अग्निस्तोमा अतिरात्रा वाजपेया अश्वमेधा पौंडरीका शतक्रतु फला अवाप्यर्थम् सालोक्या सामीप्या सारूप्या सायुज्यद्वारा ब्रह्मलोके नित्या निवास सिद्ध्यर्थम् भजंत्री विष्टभेदोभ्यं ब्रह्मलोके चिकीर्षया कन्ये ममातृतो भूया कन्ये मे देवि पार्श्वयोः कन्ये मे सर्वतो भूयास्तद्दानान् मोक्षमाप्नुयाम् विश्वंभर पंचभूता साक्षिण्य सर्वदेवता इमां कन्यां प्रदास्या विदुरां कालाजमी कन्यां सालंकृतां साक्षीं सुशीला युग्मे जते प्रयतोऽहं प्रयच्छामि सर्वकामार्थसिद्धये कन्यादान समये गोदान भूदान हिरण्यदानं दुग्धमहम् संप्रददे नमः चतुस्सागर पर्यन्तम् ब्राह्मणेभ्यः शुभम् भवतु वासिष्ठ मैत्रावरुण कौण्डिन्य त्रयारधेय प्रवरान्विता कौण्डिन्य गोत्रोद्भवस्य पौलस्य ब्रह्मणो नत्रे चतुस्सागर पर्यन्तम् ब्राह्मणेभ्यः शुभम् भवतु वासिष्ठ मैत्रावरुण कौण्डिन्य त्रयारधेय प्रवरान्विता कौण्डिन्य गोत्रोद्भवस्य भृगुमहर्षण पौत्राय चतुस्सागर पर्यन्तम् ब्राह्मणेभ्यः शुभम् भवतु वासिष्ठ मैत्रावरुण कौण्डिन्य त्रयार्षेय प्रवरान्विता कौण्डिन्य गोत्रोद्भवस्य ऋषिगमहर्षण पुत्राय चतुस्सागर पर्यन्तम् ब्राह्मणेभ्यः शुभम् भवतु वासिष्ठ मैत्रावरुण कौण्डिन्य त्रयार्षेय प्रवरान्विता कौण्डिन्य गोत्रोद्भवाय जमदग्निमहर्षिणे वराय सागर पर्यन्तम् ब्राह्मणेभ्यः शुभम् भवतु अङ्गीरस आयास्य गौतमत्रयाऋषेय प्रवरान्वित गौतमस गोत्रोद्भवस्य सुरसेन महाराजवर्मणो नत्रीम् चतुस्सागर पर्यन्तम् ब्राह्मणेभ्यः शुभम् भवतु अङ्गीरसायास्य गौतमत्रयाऋषेय प्रवरान्वित गौतमस गोत्रोद्भवस्य सौरसेन महाराजवर्मणः पौत्रीम् चतुस्सागर पर्यन्तम् ब्राह्मणेभ्यः शुभम् भवतु अङ्गीरस आयास्य गौतमत्रयाऋषेय प्रवरान्वित गौतमस गोत्रोद्भवस्य चन्द्रसेन महाराजवर्मणः पुत्रीम् चतुस्सागर पर्यन्तम् ब्राह्मणेभ्यः शुभम् भवतु अङ्गीरस आयास्य गौतमत्रयाऋषेय प्रवरान्वित गौतमस गोत्रोद्भवाम् रेणुकानाम् नीम् साक्षाल्लक्ष्मीस्वरूपिणीम् कन्याम् प्रजातात्मकर्मभ्यः प्रतिगादयामीति कन्या उदकपूर्वकम् दत्त्वा ओम् देवस्य त्वासमिदः प्रथमे अश्विनोर्वाभ्याम् उष्णोहस्ताभ्याम् प्रतिगृह्णामि राजात्मावर्णो नयतु देवि दक्षिणे कन्याम् काम प्रतिग्रहीता कामो समुद्रमागजा कामे हत्वा
ग्रंथानि कामयुत्ते हेजाते कामरक्षिणा सहस्रांगिरसस्प्रति गृह्णातु जापदये कन्या कन्यादान समये गोदान भूदान हिरण्यदानं तुभ्यमं संप्रदते नमः धर्मे दास्ते दागामे दानादि जर्धव्या नादि जरामी పదస్తమోతే అయ్యా చిలికన బెల్లం తీసుకోండి జలిబుడేయ పద్మరాగాయితా న్యస్త రాఘవ మస్తకేజ విలసత్కుంద ప్రసూనాయితా శ్రస్త శ్యామల గాయకాంతి గలిత యా ఇంద్ర నీలాయితా ముక్తాస్తా శుభదా భవంతు భవతాం శ్రీరామ వైవాహికాళిందీ కనకాంబుజక్కలజక్కాశక్కుశక్కౌస్తుభ కాశక్కోకిల పూజిత కవలయక్కౌ మోదకీ కుంకుమ కౌమారీ కలహంస పూజితర వంకైలాస శీలోద్భవ కేయోరః కమలాపతి కలశజక్కుర్వంతు మాం మంగళం అవధాన శుభలగ్నే సావధాన సుముహూర్తే సావధాన లక్ష్మీనారాయణ ధ్యాన సావధాన కరకండన కరకర ఖండేందుమూలేశ్వర ఖండం ఖండ ఘన ఖగేంద్ర ఖగనాదే కామనీ కేచర ఘోష ఘోష ఖనంగనాకువలయ ఖేభూషణ ఖేచన నిర్మాకంకన సాగర ఖగవతి కురువంతు వా మంగళం సావధాన సుముహూర్తే సావధాన శుభలక్ష్మే సావధాన లక్ష్మీనారాయణ ధ్యాన సావధాన ఇంద్రామృత్రేం లక్ష్మీం రామేశ్వరం అగోజ్రమే సుమనా సుమ దేవకామా సోనా
ओम परित्मा गिर्वनो गिरयमा भवन्तु विश्वतो रक्षाय मनोरथयो दुष्ट भवन्तु दुष्टयः। बाजा बाजा। नूतन वस्त्राभ्याम धूमाच्छाद्या योग మంత్రవర్యులు దంపతులు సరదారి శ్రీనివాస్ గారు దంపతులు అమ్మవారికి పట్టు వస్త్ర సమర్పణ చేయడం జరిగింది. ఇప్పుడు ఆ మాంగళ్య ధారణ మాంగళ్య తర్వాత మన రాష్ట్ర ప్రభుత్వం తరఫున కూడా వారు మనకి అమ్మవారికి పట్టు వస్త్ర సమర్పణ చేయడం జరిగింది. తాళిబొట్టు కూడాను దంపతులు శ్రీనివాస్ యాదవ్ గారు దంపతులు పంపించడం జరిగింది. ఇప్పుడు ఆ వాటి పూజ జరుగుతూ ఉన్నది. ఏమం హేష్టేషుమేభ్యురేమో శ్రేష్ట దేవదేవమోత్తమే దేవతా స్వారూపేశాన్ గుణ బ్రహ్మాండాయికి శ్రీరేంకాపుర దేవతా కళ్యాణోత్సవాఘేగణమణి వర్షే వర్షే ప్రయుక్తమత్సవం పరంపరావాప్యర్థం లోక కళ్యాణార్థం యోక్రమాంగ దేవతాముద్దిష్ట మాంగళ్యయోక్తృ దేవతా ప్రీత్యర్థం యోక్రమాంగ దేవతా పూజాం గరిష్యే యోక్రమాంగ దేవతాభ్యో నమః ధ్యానం. ఓం ఐంగారే ధననష్ట పంకజముఖీ శ్రీ